ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ
क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्।
ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ
क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्।
ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लीने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ
क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्। ॐ ऐं त्रिपुरसुन्दरी च विद्महे ॐ क्लीं कामेश्वरी च धीमहि ॐ सः तन्नो क्लिने प्रचोदयात्।